श्री सदाशिवभुजङ्गप्रयातस्तोत्रं पठिस्तुवा बालसुब्रह्मण्यं कलवलपल्लि कदा वा विरक्तिः कदा वा सुभक्तिः कदा वा महायोगिसंसेव्यमुक्तिः हृदाकाशमध्ये सदा संवसन्तं सदानन्दरूपं शिवं स अम्ब सदानन्दरूपं शिवं स अम्ब मीडे सुधीराजहंसैः सुपुण्यावतंसैः सुरश्रीसमेतैः सदा चारभूतैः अदोषैः सुरुद्राक्ष घोषाविशेषैः अधीनैः विभूत्यङ्गरागोज्वलाङ्ग्लैः शिवध्यानसंसक्तशुद्धान्तरङ्गैः महासेव पञ्चाक्षरीमन्त्रसिद्धैः तमोमोचकैः रेचकैः पूरकाव्यैः समुद्दीपिताधारमुख्याब्जशक्कैः हठल्लम्बिकाराजयोगप्रभावात् लुटत्कुण्डली व्यक्तमुक्तावकाशां सहस्रारपद्मस्थितां पारवारां सुता माधुरीं सातुरी क्या भी बद्धि सदा नंदन कंदई ही महायोगी ब्रुण्दई ही सदा सेर्य मानम महापुण्य पाके पुनः पुण्डरीके सदा संवसंतम सिद्धा नंदेरुप जटाजूटवाटी नट जह्नुकन्यातटिन्या समेतं महानर्घमाणिक्यकोटीरहिर प्रभा पूरितार्थेन्दुरेखावतं सं फणा भृण्मणि चारुतादर्पणात् खण्डभागं सुनेत्राणिकं सादरभ्रूविलासं समन्दस्मितास्यारविन्दं श्रयन्तं सद्वयम् नीलकण्ठं महोरस्थलं सूक्ष्ममध्यप्रदेशम् ोतमानोदरं दिव्यनाभिं कुठारेण शा वाञ्छिताभ्यां कुठारेण शा कराभ्यां मुखाब्जैः स्तुवन्तं कराब्जैः नमन्तं विधिं मानयन्तं मुनिल्लीलयन्तं मुनीलयन्तम् गणान् पोषयन्तं मृदुक्ती वदन्तं गुहं च एकदन्तं करेण स्पृशन्तं करेण स्पृशन्तं महादेवमं तद्भजेऽहं भजेऽहं भजे सदा पार्वतीसं भजेहं सदानंदम भजेहम भजे हम चिदानंदम भजे हम भजेह भुजङ्गप्रयातस्तवं साम्ब इमं ध्यानगम्यं तदेकाग्रचित्तः पठेयः सुभक्तः समर्थः कृतार्थः सदा तस्य साक्षात् प्रसन्नः शिव स्यात् इति श्रीशङ्करभगवत्पादविरचितं श्री साम्ब सदाशिव भुजङ्गप्रयातस्तोत्रम्